लक्ष्मी नारायणाभ्याम नमः, उमा महेश्वराभ्याम नमः, वाणी हिरण्यगर्भाभ्याम नमः, यति पुरन्दराभ्याम नमः, माता पित्रे चरण कमलेभ्यो नमः, इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो तीर्थेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमः, सिद्धिविद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ॐ विश्वेशं माधवं पुण्यं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकां वक्रदण्डमहाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा विनायकं कुरु मानं ब्रह्म विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकामार्थसिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। सङ्कल्पः ॐ विष्णुः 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 ॐ तत्सद्ब्रह्मा श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञाः प्रवर्तमानस्य अद्य ब्रह्मणोऽन्ये द्वितीये प्रार्धे श्रीश्वेतः वारः कल्पे सप्तमे वैवत्वन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथम चरणे भूतलोके जम्बूद्वीपे भक्तखण्डे आर्यावर्तान्तर्गते भारतदेशेः अविमुक्तवाराणसीक्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिगण्डकविराजिते भागीरथ्याः पश्चिमे दिगभागे षष्टे संवत्सराणां मध्ये राक्षस्नाम्ने संवत्सरे ते पूर्वे दक्षिणायने दक्षिणगोलः वर्षारीतौ मासानाम् उत्तमे मासेः शुभेः श्रावणमासे कृष्णपक्षेः अद्य चतुर्थ्यां महापुराणि पुण्यतिथौ शुभनक्षत्रे शुभयोगे शुभकरणेः मम स्वासान्वितायां रविवारवासान्वितायां शुभचन्द्रे शुभसूर्ये शेषेषु ग्रहेषु यथा यथा राशिस्थानसितेषु सत्सु एवं ग्रह गुणगणं शेषविशिष्टायां च पुण्यविधौ गोत्रनाम सात्मभोगेन पायित वाचिक मानसिक सांसारिक सांसारिक ज्ञात अज्ञात सर्व दोष पाप शमनार्थं शरीरे आरोग्यता संसिद्ध्यर्थं अनुग्रह अनुकूलता संसिद्ध्यर्थं अद्य दिने सप्त ब्राह्मण द्वाराः भगवती माधेश्वरी गङ्गादेवी पूजनम् अहं करिष्ये तत्रादौ श्रीगणेशं विकरोः स्मरणं च करिष्ये हरिः ओम् गणानन्दो हवामहे प्रियानन्दो प्रियपरिणो हवामहे निरीनन्दो निधिपरिणो हवामहे भजो मम प्राणमजानि गर्भगमात्मजाति गर्भगम् अम्बे अम्बिके मालिके महानयति वचन सदत्यतः सोदरिकां कान्ति समर्पयामि पयस्मानम् ॐ पयः प्रेरयाम् वायो दारे भूपायो दिव्यम् दारिभुजे वायोः पायस्वती प्रणिजः सन्तुमजम् ॐ सुद्वलस्मानम् ॐ सुद्धवालः सर्वशुद्धवालो मणिमालस आशिनः चेतः चेताघो
ओम गंधक्ष पुष्पाणि समर्पयामि। ओम